ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। पीते गरे वृषाङ्केण प्रीतास्ते मरदानवाः ममन्थुस्तरसा सिन्धुं हविर्धानी ततोऽभवत्। तामग्निहोत्रीमृषयो जगृहुर्ब्रह्मवादिनः यज्ञस्य देवयानस्य मेध्याय हविषे नृप। तत उच्चैश्रवा नाम हयो भूच्चन्द्रपाण्डुरः तस्मिन् बलिस्पृहाञ्चक्रेणेन्द्र ईश्वरशिक्षया। तत ऐरावतो नाम वारणेन्द्रो विनिर्गतः दन्तैश्चतुर्भिः श्वेताद्रेर्हरन् भगवतो महिम्। कौस्तुभाख्यमभूद्रत्नं पद्मरागो महोदधेः तस्मिन् हरिस्पृहाञ्चक्रे वक्षोऽलङ्करणे मणौ। ततो भवत्पारिजातः सुरलोकविभूषणम् पूरयत्यर्थिनो योऽर्थैः शश्वद्भुवि यथा भवान्। ततश्चाप्सरसो जाता निष्ककण्ठ्यः सुवाससः रमण्यस्वर्गिणां वल्गुगतिलीलावलोकनैः। ततश्चाविरभूत् साक्षात् श्रीरमा भगवत्परा रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामनी यथा। तस्याञ्चक्रुस्पृहां सर्वे ससुरासुरमानवाः रूपौदार्यवयोवर्णमहिमाक्षिप्तचेतसः। तस्या आसनमानिन्ये महेन्द्रो महदद्भुतम् मूर्तिमत्यः सरिच्छ्रेष्ठा हेमकुम्भैर्जलं शुचि। आभिषेचनिका भूमिराहरत्सकलौषधीः गावः पञ्चपवित्राणि वसन्तो मधुमाधवौ। ऋषयः कल्पयाञ्चक्रुरभिषेकं यथाविधि जगुर्भद्राणि गन्धर्वा नट्यश्च ननृतुर्जगुः। मेघामृदङ्गपणवमुरजानकगोमुखान् व्यनादयञ्छङ्खवेणुवीणास्तुमुलनिस्वनान्। ततोऽभिशिशिचुर्देवीं श्रियं पद्मकरां सतीं दिगिभाः पूर्णकलशैः सूक्तवाक्यैर्द्विजेरितैः। समुद्रः पीतकौशेयवाससी समुपाहरत् वरुणस्रजं वैजयन्तीं मधुना मत्तषट्पदा। भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः हारं सरस्वती पद्ममजो नागाश्च कुण्डले। ततः कृतस्वस्त्ययनोत्पलस्रजं नदद्विरेफां परिगृह्य पाणिना चचालवक्त्रं सुकपोलकुण्डलं सव्रीडहासं दधति सुशोभनम्। स्तनद्वयं चातिकृशोदरी समन्निरन्तरं चन्दनकुङ्कुमोक्षितम्। ततस्ततो नूपुरवल्गुशुञ्जितैर्विसर्पती हेमलतेव सा बभौ। विलोकयन्ती निरवद्यमात्मनः पदं ध्रुवं चाव्यभिचारि सद्गुणम्। गन्धर्वयक्षासुरसिद्धचारणत्रैविष्टपेयादिषु नान्वविन्दत। नूनन्तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तच्च न सङ्गवर्जितम्। कश्चिन्महांस्तस्य न कामनिर्जयः स ईश्वरः किं परतो व्यपाश्रयः। धर्मः क्वचित्तत्र न भूतसौहृदं त्यागः क्वचित्तत्र न मुक्तिकारणम्। वीर्यं न पुंसोऽस्त्यजवेगनिष्कृतं न हि द्वितीयो गुणसङ्गवर्जितः। क्वचिच्चिरायुर्न हि शीलमङ्गलं क्वचित्तदप्यस्ति न वेद्यमायुषः। यत्रोभयं कुत्र च सोऽप्यमङ्गलः सुमङ्गलः कश्चन काङ्क्षते हि माम्। एवं विमृश्याव्यभिचारि सद्गुणैर्वरं निजैकाश्रयता गुणाश्रयम्। वव्रे वरं सर्वगुणैरपेक्षितं रमा मुकुन्दं निरपेक्षमीप्सितम्। तस्यां सदेश उशतीन्नवकञ्जमालां माद्यन्मधुव्रतवरूथगिरोपघुष्टाम् तस्थौ निधाय निकटे तदुरस्वधाम सव्रीडः स विकसन्नयनेन याता। तस्याश्रियस्त्रिजगतो जनको जनन्या वक्षो निवासमकरोत् परमं विभूतेः। श्रीस्वाः प्रजाः सकरुणेन निरीक्षणेन यत्र स्थितैधयत साधिपतीं स्त्रिलोकान्। शङ्खतूर्यमृदङ्गानां वादित्राणां पृथुस्वनः देवानुगानां सस्त्रीणां नृत्यतां गायतामभूत्। ब्रह्मरुद्राङ्गिरो मुख्याः सर्वे विश्वसृजो विभुम् ईडिरे वितथैर्मन्त्रैस्तल्लिङ्गैः पुष्पवर्षिणः। श्रिया विलोकिता देवाः सप्रजापतयः प्रजाः शीलादिगुणसम्पन्ना लेभिरे निर्वृतिं पराम्। निःसत्त्वा लोलुपा राजन्निरुद्योगागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभूवर्दैत्यदानवाः। अथासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहुस्तां वै हरेरनुमतेन ते। अथो दधेर्मथ्यमानात् काश्यपैरमृतार्थिभिः उदतिष्ठन्महाराजपुरुषः परमाद्भुतः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणस्रग्वी सर्वाभरणभूषितः। पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः। अमृतापूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षाद्विष्णोरंशांशसम्भवः। धन्वन्तरिरिति ख्यात आयुर्वेददृगिज्यभाक् तमालोक्यासुराः सर्वे कलशं चामृताभृतम्। लिप्सन्तः सर्ववस्तूनि कलशन्तरसाहरन् नीयमाने सुरैस्तस्मिन् कलशे मृतभाजने। विषण्णमनसो देवा हरिं शरणमाययुः इति तद्दैन्यमालोक्य भगवान् भृत्यकामकृत्। मा खिद्यतमिथोऽर्थं वः साधयिष्ये स्वमायया। मिथः कलिरभूत्तेषां तदर्थे तर्षचेतसाम्। अहं पूर्वमहं त्वमिति प्रभो। देवास्वं भागमर्हन्ति ये तुल्यायासहेतवः। सत्रयाग इवैतस्मिन्नेष धर्मः सनातनः। इति स्वान् प्रत्यषेधन् वै दैतेया जातमत्सराः। दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः। एतस्मिन्नन्तरे विष्णुः सर्वोपायविदीश्वरः योषिद्रूपमनिर्देश्यं दधार परमाद्भुतम्। प्रेक्षणीयोत्पलश्यामं सर्वावयवसुन्दरं समानकर्णाभरणं सुकपोलोन्नसाननं नवयौवननिर्वृत्तस्तनभारकृशोदरं मुखामोदानुरक्तालिझङ्कारोद्विग्नलोचनं बिभ्रत्स्वकेशभारेण मालामुत्फुल्लमल्लिकां सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितम्। विरजाम्बरसंवीतनितम्बद्वीपशोभया काञ्च्या प्रविलसद्वल्गुचलच्चरणनूपुरम् सौरेडस्मितविक्षिप्तभ्रूविलासावलोकनैः दैत्ययोथपचेतः सुकाममुद्दीपयन्मुहुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे भगवन्मायोपलम्भनं नामाष्टमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।